சனி மகாப்பிரதோஷத்தில் ஸ்ரீசிவட் சரஸ்தோத்திரம் பாராயணம் ஓங்கம் பிந்துசம்யுத்தம் நியம் தயோகிண காமதம் மோட்சதம் சிவ ஓங்காராயணமோ நம நமந்தி ஊஷயோ தேவ நமன்யா नमदिदेवेशं नकारायणो नमः महादेवं महात्मानं महाध्यानपरायणं महापापहरं देवं मकारायणमो नमः शिवं शान्तं जगन्नाथं लोगानुग्रहकारकं शिवमेकपदं नित्यं सिकारायणमो नमः वाहनं वृषभोयस्य वासुके कण्ठभूषणं वामे शक्तिधरं देवं वकारायणमो नमः यत्र यत्र स्थितो देवः सर्वव्यापी महेश्वरः यो गुरु सर्वदेवानां यकारायणमो नमः षडक्षरमिदं स्तोत्रं यत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते श्रीमच्छङ्कराचार्यकृतम् ओङ्कारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मादोङ्काराय नमो नमः ॐणं नम, नमन्ति मुनयः सर्वे नमन्त्यप्सरसां गणाः

श्रं शिवं शान्तं शिवाकारं शिवानुग्रहकारणं महापापहरं तस्माचिकाराय नमो नमः ॐ वां वाहनं वृषभोयस्य वाचुकि कण्ठभूषणम् वामे शक्तिधरं देवं वकाराय नमो नमः ॐ यं यकारे संस्थितो देवो यकारं परमं शुभं यं नित्यं परमानन्दं यकाराय नमो नमः यः क्षीराम्बुदिमण्डनोद्भव महाहाहलम्बिगरं दृष्ट्वा तत्र पलायिता सुरगणान् नारायणादीं तदा सम्पीत्वा परिपालय जगदितम् विश्वादिकं शङ्करं सेव्यो नः सकलापदां परिहरन् कैलासवासी विभुः षडक्षरमिदं स्तोत्रं यत्पठे शिवसन्निधौ तस्य मृत्युभयं नास्ति ह्यपं भयं कुतः यत्कृत्यं तन्न कृतं यतकृत्यं कृत्यवत्तदाचरितम् उभयोप्रायच्चित्तं शिव तव नाम क्षरद्वयोच्चरितं शिव शिवेति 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 वा भव भवेति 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 वा हर हरेति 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 वा भज मनः शिवमेव निरन्तरम् इति श्रीमच्चङ्कराचार्यकृत कृत सम्पूर्णम्